सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सोऽपि अहमेव। गोस्वामी तुलसीदासः जगन्नाथस्वामिनः कीर्तिं श्रुत्वा तं द्रष्टुम् इच्छन् पूरीं गतवान्। भगवद्दर्शनाय तत्र महान् सम्मर्दः आसीत्। तुलसीदासः रामनाम जपन् अन्तः गतवान्। तत्र तेन दृष्टा तु हस्तपादविहीना काष्ठमयी मूर्तिः। मम आराध्यदेवः तु कमनीयमूर्तिः। एषा दारुमयी हस्तपादविहीना मूर्तिः मम इष्टदेवस्य भवितुं नार्हति इति विचिन्त्य तुलसीदासः मन्दिरात् बहिः आगतवान्। दूरं गत्वा कस्यचित् वृक्षस्य अधः उपविश्य आत्मना प्राप्तां निराशतां स्मरन् सः, हे भगवन्, एषः हस्तपादविहीनः दारुदेवः क्व? नीलाम्बुदश्यामः त्वं क्व? अहं तव दर्शनमिच्छामि, न तु काष्ठमयम् एतम् इति वदन् भगवतः प्रार्थनायां निरतः जातः। दिनद्वयं तेन एवमेव विलपनं कृतं। तदवसरे जलम् अन्नं वा न सेवितम्। तावता अये तुलसीदास, क्वास्ति भवान् इति पृच्छन् कश्चित् तमेव अन्विष्यन् उपसर्प्य तम् अभिज्ञाय, अहो भवान् तु अत्र अस्ति, मया सर्वत्र भवतः अन्वेषणं कृतम् इति अवदत्। किमर्थं मम अन्वेषणं कृतं? तुलसीदासः अपृच्छत्। देवः जगन्नाथः भवदर्थं प्रसादं प्रेषितवान् अस्ति, तस्य दानाय अहम् आगतः अस्मि, बालकः अवदत्। धिक् जगन्नाथस्य प्रसादं, किं तेन मम? प्रतिनीयतां तत्। असमाधानमिश्रितेन स्वरेण अवदत् तुलसीदासः। आर्य, जगन्नाथप्रसादः सर्वथा सुदुर्लभः। तादृशं प्रसादं भगवान् स्वयं प्रेषितवान् अस्ति भवदर्थं। सः किमर्थं निराक्रियेत? बालकः अपृच्छत्। इष्टदेवाय समर्प्य एव अहम् आहारं सेवे। एतेन दारुदेवेन प्रेषितं प्रसादं मम इष्टदेवाय कथम् अहं समर्पयेयम्? अत्रत्यमपि भवतः इष्टदेवस्य प्रतिरूपम् एव ननु? तत् कथं सम्भवेत्? दारुमूर्तिः मम इष्टदेवः कथं वा भवेत्? मम इष्टदेवस्तु कमनीयमूर्तिः, मेघश्यामसुन्दरः इति वदन् तुलसीदासः स्वस्य इष्टदेवस्य रूपवर्णनम् आरब्धवान्। सर्वं श्रुत्वा सः बालकः प्रसादपात्रं तुलसीदासस्य पुरतः संस्थाप्य, अहमेव रामः, जगन्नाथरूपमपि ममैव, श्वः प्रातः आगत्य मां पश्य इति उक्त्वा अदृश्यः अभवत्। भक्त्या प्रसादं सेवितवान् तुलसीदासः अनन्तरदिने प्रातः पुनरपि मन्दिरं गतवान्। तत्र तेन जगन्नाथबलभद्रसुभद्राणां स्थाने रामलक्ष्मणजानक्यः दृष्टाः। हे भगवन्, तव रूपवैविध्यं पामरेण मया ज्ञातुं न शक्यम् इति वदन् रामं बहुधा स्तुतवान् तुलसीदासः।